नमो नमः सुरेज्जनाः। यः एतद्धातोः लिटि लकारे प्रथम पुरुषे त्रिषु वचनेषु रूपाणि साधितानि। अद्य मध्यम पुरुषैक वचने रूपं साधनीयं तत्र च इण निषेधाय एका च उपदेशेनुदात्तात् इति सूत्रं प्रवर्तनीयं भविष्यति। तस्य सूत्रस्य व्याख्यायां कालः अधिकः अपेक्ष्यते। अतः सूचीकटाहन्यायेन प्रथमं एधाञ्चक्रिषे इति रूपं साधयामः। पश्चात् तत्र प्रवर्तितं सूत्रम् एका च उपदेशेनुदात्तात् इति व्याख्यास्यामः। एतद्धातुः वृद्ध्यर्थकः वर्तते। तस्मात् परोक्षानद्यतन भूते काले परोक्षे लिट् इति सूत्रेण लिट् लकारः एध लिट् इत्यत्र एतद्धातुः इजादिः गुरुमान् वर्तते। तस्मात् लिटि परे इजादेश्च गुरुमतो नृच्छः इत्यनेन आम् प्रत्ययः आम इति सूत्रेण लिटः लुक् आमन्तस्य प्रातिपदिकसंज्ञा शुभोत्पत्तिः मतभेदेन अभ्यादाप्सुपः इत्यनेन वा आमः इत्यनेन वा सुपो लोपो भवति। ततः एधाम् इति आमन्तात् शब्दात् परः क्रीलिट् भूलिट् अश्लिट् इति त्रयः अनुप्रयोगाः भवन्ति। प्रथमं क्रीलिट् इति अनुप्रयोग पक्षे एधाम् क्रीलिट् इति रूपं जातं। लिटः स्थाने मध्यम पुरुषैक वचन विवक्षायाम् आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति आत्मने पदे लिटः स्थाने थास् आदेशो भवति। तर्हि रूपं जातम् एधाम् क्री थास्। थासः स्थाने थासः से इति सूत्रेण से इति आदेशो भवति। रूपं जातम् एधाम् क्री से। से इत्यस्मिन् परे क्री धातोः ऋडिकारस्य सार्वधातुकार्धधातुकयोः इति गुणः प्राप्तः। तस्य किङिति च इति सूत्रेण निषेधः क्रियते। यतो हि असंयोगाल् लिट् कित् इति सूत्रेण असंयोगात् परः लिडादेशः कित् भवति। से इत्यस्य कित्वात् तस्मिन् परे किङिति च इत्यनेन गुणनिषेधे ऋडिकारस्य अत्र इदानीं यण् नास्ति प्राप्तः। यतो हि अच् परो नास्ति। तर्हि अत्र दुर्वचने च इत्यस्य प्रसंगः नास्ति। यत्र अजादेशः प्राप्तो भवति तत्र तम अजादेशं बाधित्वा पूर्वं द्वित्वं विधातुं दुर्वचने च इति सूत्रं प्रवर्तते। अत्र अच्पर्कत्वाभावात् द्वित्वं भवति। लिटि धातोरभ्यासस्य इति सूत्रेण क्री इत्यस्य द्वित्वे पूर्वस्य अभ्यास संज्ञायां ऋडिकारस्य तत्र उरत् इति अत्वे उरण् रप्रः इति रप्रत्वे कर क्री से इति जाते अभ्यासे हलादिशेषे क क्री से ककारस्य कुहोश्चुः इति चुत्वे चकारे च क्री से। अत्र से इति प्रत्ययः
वलादि वर्तते, आर्धधातुकः वर्तते, लिट् च दिडादेशस्तिङ् आर्धधातुकसंज्ञः स्यात्। तो वलादिः आर्धधातुकः यः प्रत्ययः से इति तस्य इडागमः प्राप्तो भवति आर्धधातुकस्येद् वलादेः इति सूत्रेण। वलादेः आर्धधातुकस्य इट् स्यात् इत्यर्थकेन प्राप्तः अस्ति न, से इत्यस्य इडागमः प्राप्तः अस्ति, तस्य निषेधः कर्तव्यः। केन क्रियते निषेधः? तदर्थं सूत्रम् अस्ति, एका च उपदेशेन उदात्तात् इति। सूत्रस्य व्याख्या पश्चात् करिष्यते। प्रथमम् अनेन सूत्रेण सामान्यतः अर्थं जानन्तु यह धातुः उपदेशावस्थायाम् एकाच अस्ति, अनुदात्तश्च उपदेशे वर्तते, तस्मात् धातोः परस्य वलादेः आर्धधातुकस्य इडागमो न भवति। अत्र क्री इति धातुः उपदेशे एकाच अस्ति, डुक्रियकरणे तत्र अनुदात्तश्च अस्ति, अतः तस्मात् धातोः परस्य वलादेः आर्धधातुकस्य शे इत्यस्य इटो निषेधः कृतः। इण निषेधे जाते च क्री से इति रूपं पूर्वम् एधाम इति पदं वर्तते। से इति प्रत्ययावयवस्य सकारस्य षत्वं मूर्धन्यादेशो भवति, आदेश प्रत्यययोः इत्यनेन चक्रिषे इति रूपं सिद्धं। तत्र एधाम इति पदयोगे एधाम चक्रिषे मकारस्य अनुस्वारे परसवर्णे एधां चक्रिषे इति रूपं साधितम् मध्यम पुरुषैक वचने। इदानीं येन सूत्रेण इडागमस्य निषेधः कृतः तस्य सूत्रस्य व्याख्या अपेक्षते। सूत्रमस्ति एका च उपदेशेनुदात्तात्। अस्य सूत्रस्य अर्थं विधातुं अनुवृत्तिः करणीया। कस्य? धातोः इति पदस्य। ऋणीत इद् धातोः इति सूत्रात् धातोः इति पदम् अनुवर्त्यते। किंच इट् न स्यात् इति अर्थः अस्ति, अतः इट् इति पदं न इति पदं च उभे अपि पदे अनुवर्तनीये। नेड् वशीकृति इति सूत्रात्। यद्यपि सूत्रार्थे बलादेः आर्धधातुकस्य इति उक्तमस्ति, तयोः बलादेः इति आर्धधातुकस्य इति पदयोः सूत्रे पाठो नास्ति, अनुवृत्तिरपि नास्ति। यत्र इमे पदे स्तः, कुत्र स्तः? आर्धधातुकस्येद् बलादेः इति सूत्रे। तत् सूत्रं तु अस्मात् सूत्रात् अतिव्यवहितं परं वर्तते। अतः तस्मात् अनुकर्षः परतः पूर्वस्मिन् अनुकर्षो भवति, पूर्वतः परस्मिन् अनुवृत्तिर्भवति। अनुकर्षः कर्तव्यः इत्यपि कथनं न रोचते, यतो हि तत् सूत्रं दूरव्यवहितं वर्तते। इदं सूत्रम् अस्ति सप्तमाध्यायस्य द्वितीयपादस्य दशमम्। आर्धधातुकस्येद् बलादेः इति सूत्रम् अस्ति 35तमम्। मध्ये 24 सूत्राणि सन्ति, अतः दूरव्यवहितं तत्। तर्हि कथं सूत्रस्य अर्थे आर्धधातुकस्य बलादेः इति अर्थः क्रियते? तत्र वक्तव्यं स्वयं आर्थिकः अर्थः, न तु शाब्दिकः। शब्दतः लभ्यः अर्थो नास्ति,
अपि तु अर्थतः लब्धः अस्ति। किं तात्पर्यम्? इडागमस्य निषेधः अनेन सूत्रेण क्रियते। इडागमः कस्य भवति? नूनं वलादेः आर्धातुकस्यैव। आर्धातुकस्य वलादेः इति सूत्रेण इडागमो भवति। स इडागमः कस्य भवति? वलादेः आर्धातुकस्य। यस्य इडागमो विहितः तस्यैव तु निषेधः कर्तुं शक्यते। अन्यस्य विहितः निषेधः अन्यस्य भविष्यति, तथा न भवति। अतः अर्थतः अयम् अर्थः लभ्यते अत्र बलादेः आर्धातुकस्य इति। सूत्रे त्रीणि पदानि सन्ति। एकाचः इति पंचम्येकवचनान्तम्, अनुदात्तात् इत्यपि पंचम्येकवचनान्तम्, द्वयोः पदयोः मध्ये वर्तते उपदेशे इति सप्तम्येकवचनान्तम्। धातोः इति यत् अनुवृत्तं तदपि पंचम्येकवचनान्तम्। एकाचः इति अनुदात्तात् इति उभे अपि पदे धातोः इत्यस्य विशेषणे स्तः। कीदृशो धातुः? एकाच धातुः। पुनश्च कीदृशो धातुः? अनुदात्तो धातुः। धातोः एकाच्त्वम् अनुदात्तत्वं वा कुत्र ग्राह्यम्? तत्र उक्तम् उपदेशे। उपदेशे यो धातुः एकाच, किंच उपदेशे यो धातुः अनुदात्तः। तादृशात् धातोः परस्य वलादेः आर्धातुकस्य इडागमो न भवति इति सूत्रार्थः जायते। अतएव वृत्तौ उक्तम् उपदेशे यो धातुः एकाच अनुदात्तश्च। उपदेशयो धातुः एकाच, उपदेशयो धातुः अनुदात्तश्च। ततः परस्य बलादेः आर्धातुकस्य इण न स्यात्। अत्र साधिते प्रयोगे यदाञ्च कृषे इत्यत्र उपदेशयो धातुः एकाच डुक्रीकरणे क्री धातुः स च अनुदात्तः वर्तते। अनुदात्तानां धातूनां संग्रहः अनुपदम एव आचार्यैः वक्ष्यते। तर्हि तस्मात् क्री धातोः परस्य वलादेः आर्धातुकस्य से इत्यस्य इडागम निषेधः अनेन सूत्रेण क्रियते। तो सूत्रस्य सामान्यतः अर्थस्तु ज्ञातः, किमपि काठिन्यं नास्ति। यो धातुः उपदेशे एकाच अपि वर्तते, अनुदात्तश्च वर्तते, तस्मात् धातोः परस्य वलादेः आर्धातुकस्य इडागमो न भवति। अत्र विचारणीयम्। किं विचारणीयम्? उपदेशे इति मध्ये यत् पदं तस्य अन्वयः एकाचः इत्यनेन एव यदि क्रियेत तदा किं कश्चन दोषः अस्ति, काचन आपत्तिः अस्ति? यदि नास्ति तर्हि उभाभ्याम् अपि पदाभ्याम् अन्वयः किमर्थं क्रियते? अथवा उपदेशे इत्यस्य अन्वयः अनुदात्तात् इत्यनेनैव यदि क्रियते तदा को दोषः, का हानिः? येन उपदेशे इत्यस्य उभयत्र पूर्वत्रापि परत्रापि अन्वयो विधीयते। तत्र उभयत्रापि अन्वय विधाने किमपि प्रयोजनम् अस्ति? यदि अस्ति तदा वक्तव्यम्। विचारयन्तु। यदि उपदेशे इत्यस्य अन्वयः एकाचः इत्यनेनैव पदेन स्यात्, अनुदात्तात् इत्यनेन पदेन न स्यात्,
तर्हि सूत्रस्य अर्थो भवेत् उपदेशे यो धातुः एकाच तादृशात् अनुदात्तात् धातोः परस्य अर्धातुकस्य इडागमो न भवति। तदा किं स्यात्? क्री धातुः उपदेशे एकाच वर्तते, तस्मात् धातोः तुमुनि प्रत्यये कृते तुमुन् प्रत्ययो भवति कृत प्रत्यय प्रसंगे पठिष्यामः, कृदन्त प्रकरणे पठिष्यामः। तुमुनि तुम इति अवशिष्यते, नकारस्य इति संज्ञा वर्तते, अतः तुमुन् प्रत्ययः नित वर्तते। क्री धातोः तुमुनि प्रत्यये कृते रूपं भवति कर्तुम्। तत्र यह तुमुन् प्रत्ययः सः बलादिः अर्धातुकः वर्तते, अतः तस्य प्राप्तस्य इडागमः निषेधव्यः, इडागमस्य निषेधो विधातव्यः। केन सूत्रेण? अनेनैव सूत्रेण। किन्तु यदि अर्थः क्रियते उपदेशे यो धातुः एकाच, तो क्री धातुः उपदेशे एकाच अस्ति, अर्थः घटितः। किन्तु अनुदात्तात् इत्यत्र उपदेशे इत्यस्य अन्वयो यदि न विधीयते तर्हि अर्थो भवति यह धातुः अनुदात्तश्च, अनुदात्तः इति पदम् अविशेषितम्, तस्मात् धातोः परस्य आर्धातुकस्य इडागमो न भवति। अत्र तुमुनि प्रत्यये कृते सति नकारस्य संज्ञा विधानात् तुमुनि, तुमुन् प्रत्ययः नित वर्तते, अतः नित्यादिर्नित्यम् इत्यनेन नित प्रत्ययान्तस्य कर्तुम् इत्यस्य किं भवति? आद्युदात्त स्वरो भवति। उपदेशे यद्यपि क्री धातुः अनुदात्तः अस्ति, किन्तु तुमुनि प्रत्यये कृते सति तुमुनः नित्वात् कर्तुम् इत्यस्य निदन्तत्वात् नित्यादिर्नित्यम् इति सूत्रेण किं भवति? आद्युदात्तत्वं भवति, अर्थात् क्री धातुः उदात्तः जातः, कर्तुम् इत्यत्र क्री धातुः उदात्तः संजातः, अनुदात्तः नास्ति। अतः उदात्तात् क्री धातोः परस्य तुमुनः इडागम निषेधो न भवितुं शक्नोति, इडागमस्तत्र प्राप्तः। अतः कर्तुम् इत्यस्य रूपस्य असिद्ध्यापत्तिः जाता। तन्निवारणाय उपदेशे इति पदस्य अनुदात्तात् इत्यनेनापि सह संबंधः आवश्यकः। यदा उच्यते यो धातुः उपदेशे एकाच यश्च उपदेशे अनुदात्तः तस्मात् परस्य, तदा क्री धातुः तुमुनि प्रत्यये कृते सति नित्यादिर्नित्यम् इत्यनेन यद्यपि उदात्तः संजातः, परंतु उपदेशावस्थायां धातु उपदेश काले सः अनुदात्तः एव वर्तते। अतः सूत्रः घटितः, क्री धातुः उपदेशे एकाच, क्री धातुः उपदेशे अनुदात्तः, अतः तस्मात् परस्य तुमुनः इडागम निषेधो भवति। इष्ट रूप सिद्धि जायते। कदा जायते? यदा उपदेशे इत्यस्य अन्वयः अनुदात्तात् इत्यनेनापि सह क्रियते तदा। अतः उपदेशे इत्यस्य अनुदात्तात् इत्यनेनापि संबंधः आवश्यकः। परंतु पुनरपि विचारः उत्पत्स्यते, यदि अनुदात्तात् इत्यनेन सह उपदेशः उपदेशे इत्यस्य अन्वयः आवश्यकः तर्हि तेनैव भवतु। एकाचः इत्यनेन मा भूत्, यो धातुः एकाच किंच उपदेशे
अनुदात्तः तस्मात् परस्य आर्धातुकस्य इण् न अयमेव अर्थो भवतु। पुनः उपदेशे इत्यस्य एकाचः इत्यनेन सह अन्वयः किमर्थं क्रियते? प्रश्नो जायते न वा? प्रश्नो जायते। अस्यापि प्रश्नस्य उत्तरं दातव्यम्। तद् उत्तरं किं भविष्यति? इदमेव साधितं यद् रूपं च क्रीषे। अत्र क्री धातुः उपदेशे अनुदात्तः वर्तते। अतः तस्मात् परस्य से इत्यस्य इडागम निषेधो विवक्षितः। किंतु यदि उपदेशे इत्यस्य अन्वयः एकाचः इत्यनेन न क्रियते तदा अर्थो भवति यो धातुः उपदेशे अनुदात्तः एकाच्च। एकाच इति तु अविशेषितम्, सर्वदा एकाच एव यः स्यात्। तस्मात् परस्य अर्धातुकस्य इडागम निषेधो भविष्यति। क्री धातुः चक्रिषे इति प्रयोगे एकाच नास्ति। द्वित्वे कृते लिटि धातुरनभ्यासस्य इत्यनेन क्री शब्दस्य द्वित्वे कृते क्री क्री से अभ्यास कार्ये च क्री से इति रूपम् अस्ति। अत्र क्री धातुः अनेकाच वर्तते, एकाच तु नास्ति। यदा अस्माभिः सूत्रस्य अर्थः करिष्यते यो धातुः एकाच किंच यो धातुः उपदेशे अनुदात्तः तस्मात् परस्य अर्धातुकस्य इण् न स्यात् तर्हि चक्रिषे इत्यत्र इडागम निषेधो भविष्यति? नैव भविष्यति। कुतो न भविष्यति? यतो हि अत्र क्री धातुः एकाच नास्ति, द्वित्वे कृते अनेकाच संजातः अस्ति। अतः तस्मात् परस्य अर्धातुकस्य इडागम निषेधः अशक्यो भविष्यति। अनिष्ट रूपापत्तिः स्यात्। चकरीषे इति अनिष्टं रूपम् आपद्येत। अतः तन्निवारणाय उपदेशे इति पदस्य एकाचः इत्यनेनापि सह अन्वयः आवश्यकः। गन्तुं कर्तुम् इत्यादौ इण् निषेधाय अनुदात्तात् इत्यनेनापि सह उपदेशे पदस्य अन्वयः आवश्यकः। एवञ्च उपदेशे इति पदं पूर्वत्र एकाचः इत्यनेन परत्र अनुदात्तात् इत्यनेनापि अन्वीयते। उभयत्र अन्वयो भवति। कथं? देहली दीपक न्यायेन। दीपकः यदि कक्षस्य अभ्यन्तरे स्थाप्यते तर्हि अभ्यन्तरे एव प्रकाशो भवति। यदि बहिः स्थाप्यते तदा बहिरेव प्रकाशो भवति। बहिर्देशम् एव प्रकाशयति दीपकः। किन्तु स एव दीपकः यदा अभ्यन्तर देशस्य बाह्य देशस्य च मध्ये यः देशः देहली रूपकः देशः तत्र स्थाप्यते चेत् तेन दीपकेन कक्षस्य अंतर्देशः अपि प्रकाश्यते, बहिर्देशः अपि प्रकाश्यते। तथैव अत्रापि सूत्रकारेण द्वयोः पदयोः मध्ये यत् उपदेशे इति पदं निहितं तेन उपदेशे इति पदेन पूर्वस्य एकाचः इत्यस्यापि परस्य अनुदात्तात् इत्यस्यापि संबंधो भवति। अतः सूत्रस्य अर्थः निर्गलति। यो धातुः उपदेशे एकाच यश्च धातुः उपदेशे अनुदात्तः तस्मात् धातुः परस्य बलादेः अर्धातुकस्य इडागमो न भवति। एतादृशे अर्थे कृते नास्ति कश्चन दोषः। अतएव ग्रंथकृता उक्तम् उपदेशे
इति उभयान्वयी। उभयम उभयम किम पूर्वम एकाचः इति पदम परम अनुदात्तात् इति पदम तेन उभयेन उभाभ्याम अपि पदाभ्याम सह उपदेशे इति पदस्य अन्वयः अस्ति। अन्वयः अस्ति यस्य स अन्वयी। नपुंसकलिंगे अन्वयी ह्रस्वान्तं भवति, पुल्लिंगे अन्वयी दीर्घान्तं स्यात्। उपदेशे इति पदम उभयान्वयी पूर्वेण चापि परेण चापि अन्वीयते इष्ट प्रयोग संसिद्ध्यर्थम तेन कर्तुम इत्यत्रापि न दोषः। उपदेशे अनुदात्तत्वात् क्री धातोः चक्रिषे इत्यत्रापि न दोषः। उपदेशे एकाच्त्वात् क्री धातोः इष्टं सिद्धं दोषः कश्चन नास्ति। अतः एतादृशः अर्थः कृतः। अग्रिमाः याः पंक्तयः सन्ति तासां व्याख्यानाय अर्थबोधाय भूमिका पूर्वपीठिका ज्ञातव्या। ग्रंथकारैः उच्यते स्मरन्ति एकाचः इति किं यंगलुग व्यावृत्तिर्यथा स्यात् स्मरन्ति स्थिपाशपानुबन्धेन निर्दिष्टं यद् गणेन च यत्रैकाच ग्रहणं चैव पंचैतानि न यंलुकी इति। किमर्थम् इमाः पंक्तयः उक्ताः? तत्र विचार्यते यत् ये धातवः उपदेशे अनुदात्ताः सन्ति, धातु उपदेश काले अनुदात्त रूपेण पठिताः ये धातवः सन्ति ते सर्वे संगृहीताः सन्ति। अनुपदम एव तेषां संग्रहः ग्रंथकारैः वक्ष्यते। ओद्रडिदन्तैर्यौतिरूक्ष्णु षें स्नु नु क्षु श्वीडिं श्रीभिः ब्रिंग ब्रियभ्यां च विनयिकाचो जन्तेषु निहताः स्मृताः। यतो हि अजन्तेषु धातुषु अनुदात्ताः अधिकाः सन्ति। ये अनिटः सन्ति अनुदात्ताः ते अधिकाः सन्ति। कुत्र? अजन्तेषु धातुषु। सेटः अनुदात्त भिन्नाः न्यूनाः सन्ति। अतः ये सन्ति न्यूनाः ते संगृह्यन्ते गण्यन्ते तेषां गणना क्रियते। अधिकानां गणनापेक्षया न्यूनानां गणना लघीयसी भवति। लाघवात् सेटाम् अनुदात्त भिन्नानां धातूनां गणना कृता अजन्तेषु। ऊद उदन्ताः, ऋडीत् ऋडिदन्ताः, यौति यु रु क्ष्णु शीं स्नु नु क्षु श्वी दीं श्री ब्रिंग ब्रिय एते धातवः अजन्तेषु न सन्ति अनुदात्ताः। एतैर्विना अन्ये एतेभ्यो भिन्नाः अन्ये ये अजन्ताः धातवः ते सन्ति अनुदात्ताः। ऊदृढिदन्तैर्विना यौति रूक्ष्णु शीं स्नु नु क्षु श्वी डीं श्रीभिः विना ब्रिंग ब्रियभ्यां च विना अजन्तेषु एकाच ध्येयम् एकाच निहताः स्मृताः। के धातवः अनुदात्ताः सन्ति?
ये एकाचः सन्ति, अनेकाचो न, एकाचः एव धातवः ऊदृढदन्तादि भिन्नाः अजन्तेषु अनुदात्ताः सन्ति। अत्र दृष्टिः निपातनीया, ये धातवः एकाचः सन्ति ते एव अनुदात्ताः सन्ति, अर्थात अनेकाचः धातवः अनुदात्ताः नैव सन्ति। हलन्तेषु हलन्तेषु अनुदात्ताः न्यूनाः सन्ति, अनुदात्त भिन्नाः षेटकाः अधिकाः सन्ति। अतः हलन्तेषु ये अनुदात्ताः सन्ति ते परिगणिताः, तेषां गणना कृता। शक लृ पच मुच ऋच बच बिच सिच प्रच्छ त्यज निजिर भजः इत्यादि भी कारिका भी। तत्र ये परिगणिताः सन्ति येषां येषां धातूनां गणना वर्तते पश्यन्तु ते सर्वेपि एकाचः एव सन्ति। परिगणतेषु कोऽपि धातुः अनेकाच नास्ति। यथा अजन्तेषु अपि एकाचः एव धातवः अनुदात्ताः सन्ति, हलन्तेषु अपि परिगणिताः सर्वेपि धातवः ये अनुदात्ताः ते एकाचः एव सन्ति। कोऽपि अनेकाच धातुः अनुदात्तः नास्ति। तदा एकाच उपदेशेनुदात्तात् इति सूत्रे एकाचः इति पदस्य ग्रहणं किमर्थम्? अयं प्रश्नः। किं सूत्रयितव्यम्? उपदेशेनुदात्तात् इत्येतावदेव। इयं तु शंका नास्ति यत् उपदेशेनुदात्तात् इत्येव उक्ते अनेकाचकात् अपि धातोः परस्य आर्धातुकस्य इडागम निषेधो भविष्यति। इयं शंका तु न कर्तुं शक्यते। कुतः? यतो हि कोऽपि धातुः यः अनुदात्तः सः अनेकाच नास्त्येव, सर्वे अनुदात्ताः एकाचः एव सन्ति। अतः सूत्रे एकाचः इति पदस्य ग्रहणस्य कापि आवश्यकता नास्ति इति प्रश्नः अस्ति मनसि। तस्य प्रश्नस्य समाधानाय ग्रन्थकृता इयं पंक्तिः उक्ता। एकाचः इति किम् इति प्रश्नः विवृतः। एकाचः इति किम् इति प्रश्नस्य कः आशयः इति व्याख्यातम्। तस्य प्रश्नस्य समाधानाय उत्तरं वक्ति आचार्यः यं लुग् व्यावृत्तिर्यथा स्यात्। अर्थात एकाचः इति पदं व्यर्थं सज ज्ञापयति। ज्ञापनार्थम एकाचः इति पदम् किं ज्ञापयति? यद एकाचः इति पद घटितं सूत्रं यं लुकि न प्रवर्तते। यत्र एकाचः इति पदं भवति यस्मिन् सूत्रे तत् सूत्रं यं लुकि न प्रवर्तते इति ज्ञापनार्थं सूत्रे एकाचः इति पदं दत्तम् अस्ति। ज्ञापनस्य पूर्णं स्वरूपम् आचार्याः वदन्ति, स्मरन्ति। आचार्याः स्मरन्ति, कथयन्ति। किं कथयन्ति? अनया कारिकया ज्ञापनस्य संपूर्णं स्वरूपम् उक्तमस्ति। स्तिपा शपा अनुबन्धेन निर्दिष्टं यद् गणेन च यत्र एकाच ग्रहणं चैव पंच एतानि न यंगलुकी। एतानि पंच कार्याणि यंगलुकी प्रकरणे न भवन्ति। कानि? स्तिपा निर्दिष्टं, शपा निर्दिष्टं, अनुबन्धेन निर्दिष्टं,
गणेन निर्दिष्टम च अयत्र एकाच ग्रहणम च एतानि पंचविधानि सूत्राणि न प्रवर्तन्ते यंलुकी एतस् ज्ञापनार्थम एव एकाचः इति पदम दत्तमस्ति अस्याः कारिकायाः व्याख्यानम् अग्रे च अस्मिन् सूत्रे याः पंक्तयः सन्ति ग्रन्थे तासां पंक्तीनां व्याख्यानम् अग्रिमे पाठे अस्माभिः विधेयम् समयाभावात् अद्य अत्रैव विरम्यते। ओम शांति शांति शांति।